हरिः ॐ। नमस्ते रुद्रमन्यभूतौ दैकवे नमः। बाहुभ्यां मुदवे नमः। जाते रुद्रशिवात्तनूरघोरा पापकाशिनी दयान सन्वासन्तमया गिरिशन्ताभिचाकशी जामि पुङ्गिरिशन्तहसे बिभर्गसवे शिवाङ्गिरित्रतां कुर्माहि पुंसीः पुरुगं जगत् शिवेन वचसा त्वा गिरिसा चावदामसि जथानः सर्वमिजदय क्षमगुं सुमना असत् अजगोचरधिवक्ता प्रथमो देव्योऽभिगक् अहिस्त सर्वाञ्जं भयन्त सर्वाश्च जातु धान्यो धराचीः परासुव असौजसाम्रौ अरुणौ तव बृहो सुमङ्गलः जय जैनगुं रुद्रा अभितो दिक्षुसिताः सहस्रसौ वैखागुभेरयीमहे असौ धौव सर्वतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः सदृशो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीनुके अदोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनसमुभयो राज्ञोर्जाम्याजास्यते हसैघवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो वाणमा उत अनेसन्यस्य जाइगव आभुरस्य निगङ्गदिः जाते हेतिर्मेढुष्टुमहसे बभूवते धनुः तयास्मान् विश्वतक्षमय क्षमया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। असौज इगुरिसवारे अस्मन्निदेहितं मा अवतत धनुषगुं सहस्राक्षसते कुधे निषीड्य शल्याण मुखाना शिवो न सुमना भव नमस आयुधायाना तदाय विष्णवे उभाभ्यां मुदते नमो बाहुभ्यां तव धन्वने मानो महन्तमुदमानो।